सयन्ति हिमाचलम् नैव तादृक्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् ज्ञायताम् काव्यसौ देवी गृह्यताम् चासुरेश्वरा श्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा साधु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायम् तथैवोच्चैश्ववाहयः विमानम् हंससंयुक्तमेतत्तिष्ठति तेऽङ्गने रत्नभूतमिहानीतम् यदासीद्वेधसोद्भुतम् निधिरेशम निशम्येति वचः शुम्भः सददा चण्डमुण्डयोः।